श्रीमद् रामायणे सुन्दरकाण्डे नवमः सर्गः। तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः। अर्धयोजनविस्तीर्णम् आयतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलं। मार्गमानस्तु वैदेहीं सीताम् आयतलोचनां सर्वतः परिचक्राम हनुमान् हरिसूदनः। उत्तमं राक्षसावासं हनुमान् अवलोकयन् आससादातलक्ष्मीवान् राक्षसेन्द्रनिवेशनं। चतुर्विशाणैर्द्विरदैः त्रिविशाणैस्तदैव च परिक्षिप्तम् असम्बाधं रक्ष्यमाणमुदायुधैः। राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृदाभिश्च विक्रम्य राजकन्याभिरावृतं। तन्नक्रमखराकीर्णं तिमिङ्गिलजशाकुलं वायुवेगसमाधूतं पन्नगैरिव सागरं। याहि वैश्रवणे लक्ष्मीः या चेन्द्रे हरिवाहने सा रावणगृहे सर्वाः नित्यमेवानपायिनी। या च राज्ञः कुबेरस्य यमस्य वरुणस्य च दादृशी तद्विशिष्टा वा वृद्धिरक्षो गृहेष्विह। तस्य हर्म्यस्य मध्यस्थं वेश्मचान्यत् सुनिर्मितं बहुनिर्यूहसङ्कीर्णं ददर्श पवनात्मजः। ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितं। परेण तपसा लेभे यत्कुबेरपितामहात् कुबेरमोजसा जित्वा लेभे तत् राक्षसेश्वरः। ईहामृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तम् इव च श्रिया मेरुमन्दरसङ्काशैः आलिगद्भिरिवाम्बरं कूटागारैः शुभाकारैः सर्वदः समलङ्कृतं। ज्वलनार्घप्रतीकाशं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रवरवेदिकं। जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानील मणिप्रवरवेदिकं। विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तूलाभिश्च मुक्ताभिः तलेनाभिविराजितं। चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमं। विमानं पुष्पकं दिव्यम् आरुरोह महाकपिः तत्रस्तस्य तदा गन्धं पानभक्ष्यान्नसम्भवं। दिव्यं सम्मूर्छितं जिग्रत् रूपवन्तं इवानिलं। सगन्धस्थं महासत्वं बन्धुर्बन्धुमिवोत्तमम्। इतयेहीत्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितशालां ददर्श महतीं शुभां। रावणस्य मनः कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविराजितां स्फाटिकैरावृततलां दन्तान्तरितरूपिकां। मुक्ताभिश्च प्रवालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषितां। समैः रुजिभिरत्युच्चैः समन्तात् सुविभूषितैः स्तम्भैः पक्षैरिवात्युच्चैः दिवं सम्प्रस्थितामिव। महत्या कुतयास्तीर्णां पृथिवीलक्षणाङ्कया
पृथिवीम् इव विस्तीर्णां सराष्ट्रगृहमालिनीं नादितामत्तविहगैः दिव्यगन्धादिवासितां पराद्यास्तरणोपेतां रक्षोदीपनिषेवितां धूम्रामगरुधूपेन विमलां हंसपाण्डरां चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभां मनःसंह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियःसञ्जननीमिव इन्द्रियाणीन्द्रियार्थैः च पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयम् इन्द्रस्येयं पुरी भवेत् सिद्धिर्वेयं परा हि स्यात् इत्यमन्यत मारुतिः प्रत्यायतैवापश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैः देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्तेवाभ्यमन्यत ततो पश्यत् कुतासीनं नानावर्णाम्बरस्रजं सहस्रं वरनारीणां नानावेशविभूषितं परिवृद्धिर्धरात्रे तु पाणनिद्रावशङ्गतं क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषणं निःशब्दहंसभ्रमरं यथा पद्मवनं महत् तासां संवृददन्तानि मीलिताक्षानि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषितां प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बुभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव पुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यद श्रीमान् उपपद्या महाकपिः मेनेहि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभेशाला ताभिस्त्रीभिर्विराजिता शारदीव प्रसन्नाद्यौः ताराभिरभिशोभिता स च ताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपति श्रीमां ताराभिरभिसंवृतः याच्च वन्देम्बरात्ताराः पुण्यशेषसमावृताः इमास्ता सङ्गदा कृष्णा इति मेने हरिस्तदा ताराणाम् इव सुव्यक्तं महतीनां सुभाचिषां प्रभावर्णप्रसादाच्च विरेजुस्तत्र योषिताम् व्यावृद्धरुकुचपीनस्रक् प्रकीर्णवरभूषणाः पाणव्यायाम् अकालेषु निद्रावहृतचेतसः व्यावृद्धतिलका काचित् उत्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काचित् परमयोषितः मुक्ताहारावृताश्चान्याः काचित् विस्त्रस्तवाससः व्याविद्धरशनादामाः किशोर्यैव वाहिताः अकुण्डलधराश्चान्याः विच्छिन्नमृदिदस्रजः गजेन्द्रमृदिदा पुल्लाः लता इव महावने चन्द्रांशुकिरणाभाश्च हाराकाशांचिदुत्कटाः हंसा इव बभुःसुप्ताः तनमध्येषु योषिताम् अपरासां च वैदूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः आपगा इव तारेजुः जगनैः पुलिनैरिव
किङ्किणीजालसङ्कोशाः ता हेम विपुलाम्बुजाः भावग्राहाय यशस्तीराः सुप्तानत्यैव बभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ता च कासाञ्चित् मुखमारुतकम्बिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पदाकाः इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णासु वर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्रकासाञ्चित् कुण्डलानि सुभाक्षिषां मुखमारुतसम्पर्कात् मन्दं मन्दं सुयोषितां शर्करासवगन्धैः च प्रकृत्या सुरभिः सुखः तासां वदननिश्वासः शिशेवे रावणं तदा रावणननशङ्का च रावणाननशङ्का च काचित् रावणयोषितः मुखानि स्म सपत्नीनाम् उपाजिघ्रन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरं तदा बाहून् उपनिधान्यान्याः पारिहार्य विभूषितान् अंशुकानि च रम्यानि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्याः तस्या काचित् पुनर्भुजम् अपरा त्वङ्गम् अन्यस्याः तस्या चाप्यपरा भुजौ ऊरू पार्श्वकटिपृष्ठम् अन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यः मदस्नेहवशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमानासु मध्यमाः एकीकृतभुजाः सर्वाः सुषुपुस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रे शुशुभे मत्तषट्पदा लतानां माधवे मासि पुल्लानां वायुसेवनात् अन्योन्यमाला ग्रथितं संसक्तकुसुमोच्छयं व्यतिवेष्टित सुगन्धम् अन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं त्रिवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेगः शक्य आदातुं भूषणाङ्गाम्बरस्रजां रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रैक्षन्ता निमिषा इव राजर्षिपितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च या कन्याः तस्य कामवशं गताः युद्धकामेन ताः सर्वा रावणेन हृता स्त्रियः समदा मदनेनैव मोहिताः काचिदागताः न तत्र काचित् प्रमदा प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विनावरार्हां जनकात्मजां तां न चाकुलीना च न हीनरूपा नादक्षिणा उपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमायता राक्षसराज्यभार्याः सुजातमस्येति हि साधुबुद्धेः पुनश्च सोचिन्त्य दात्तरूपः ध्रुवं विशिष्टा गुणदो हि सीता अतायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म
इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे नवमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।